श्रीमद्भागवते महापुराणे पंचमस्कन्धे अथ षोडशोऽध्यायः। राजोवाच उक्तस्त्वया भूमण्डलायामविशेषो यावदादित्यस्तपति यत्र चासो ज्योतिषां गणैश्चन्द्रमा वासः दृश्यते तत्रापि प्रियव्रतरथचरणपरिखातैः सप्तभिः सप्तसिन्धव उपक्लृप्ता यत एतस्याः सप्तद्वीपविशेषविकल्पस्त्वया भगवन् खलु सूचित एतदेवाखिलमहं मानतो लक्षणतश्च सर्वं विजिज्ञासामि। भगवतो गुणमये स्थूलरूप आवेशितं मनो ह्यगुणेऽपि सूक्ष्मतम आत्मज्योतिषि परे ब्रह्मणि भगवति वासुदेवाख्ये क्षममावेशितुं तदुहैतत् गुरो अर्हस्यनुवर्णयितुमिति। ऋषिरुवाच न वै महाराज भगवतो मायागुणविभूतेः काष्ठां मनसा वचसा वाधिगन्तुमलं विबुधायुषापि पुरुषः तस्मात् प्राधान्येनैव भूगोलकविशेषं नामरूपमानलक्षणतो व्याख्यास्यामः। यो वायं द्वीपः कुवलयकमलकोशाभ्यन्तरकोशो नीतयोजनविशालः समवर्तुरो यथा पुष्करपत्रम् यस्मिन्नववर्षाणि नवयोजनसहस्रायामानि अष्टभिर्मर्यादागिरिभिः सुविभक्तानि भवन्ति। येषां मध्ये इलावृतं नामाभ्यन्तरवर्षं यस्य नाभ्यामवस्थितः सर्वतः सौवर्णः कुलगिरिराजो मेरुः द्वीपायामसमुन्नाहः कर्णिकाभूतः कुवलयकमलस्य मूर्धनि 32,000 मूले 16,000 तावतान्तर्भूम्यां प्रविष्टः। उत्तरोत्तरे नीलावृतं नीलः श्वेतः शृङ्गवानिति त्रयोरम्यकहिरण्यमयकुरूणां वर्षाणां मर्यादागिरयः प्रागायता उभयतः क्षारोदावधयो 2,000 एकैकशः पूर्वस्मादुत्तरवुत्तरो दशांशाधिकांशेन दैर्घ्य एव क्रसन्ति। एवं दक्षिणे नीलावृतं निषदो हेमकूटो हिमालय इति प्रागायता यथा नीलादयो ऐतयोजनोच्छेदा हरिवर्षकिम्पुरुषभारतानां यथासङ्ख्यं तथैवेलावृतमपरेण पूर्वेण च माल्यवद्गन्धमादनौ आनीलनिषधायतो 2,000 पप्रथतुः केतुमालभद्राश्वयोः सीमानं विदधाते। मन्दरो मेरुमन्दरः सुपार्श्वः कुमुद इति ऐतयोजनविस्तारोन्नाः मेरो चतुर्दिशमवष्टम्भगिरय उपक्लृप्ताः। चतुर्श्वेतेषु च्यूतजम्बूकदम्बन्यग्रोधाश्चत्वारः पादपप्रवराः पर्वतके तव इव अधिसहस्रयोजनोन्नाः तावद्विटपविततयः शतयोजनपरिणाः हृदाश्चत्वारः पयोमध्युक्षुरसमृष्टजला यदुपस्पर्शिन उपदेवगणा योगैश्वर्याणि स्वाभाविकानि भरतर्षभधारयन्ति। देवोद्यानानि च भवन्ति चत्वारि नन्दनं चैत्ररथं वैभ्राजकं सर्वतो भद्रमिति। येष्वमरपरिवृढाः सहसुरललनाललामयूथपदय उपदेवगणैरुपगुह्यमान महिमानः किल विहरन्ति। मन्दरोत्सङ्ग 11,000 गिरिशिखरस्थूराणि फलानि अमृतकल्पानि पतन्ति। तेषां विशीर्यमानानाम् अतिमधुरसुरभिसुगन्धिबहुलारुणरसोदेनारुणोदानामनदि मन्दरगिरिशिखरान् निपतन्ति पूर्वेणेलावृतमुपप्लावयति। यदुपजोषणात् भवान्या अनुचरीणां पुण्यजनवधूनाम् अवयवस्पर्शसुगन्धवातो 10 योजनं समन्तादनुवासयति। एवं जम्बूफलानाम् अत्युच्चनिपातविशीर्णानाम् अनस्थिप्रायाणाम् इभकायनिभानां रसेन जम्बूनामनदी मेरुमन्दरशिखरात् ऐतयोजनात् अवनितले निपतन्ति। दक्षिणेनात्मानं यावदिलावर्तम् उपस्यन्दयति तावदुभयोरपि रोधसौर्या मर्तिका तद्रसेनानुविद्यमाना वायुवर्कसंयोगविपाकेन सदामरलोकाभरणं जाम्बूनदं नाम सुवर्णं भवति। यदुहवाव विबुधादयः सह युवतिभिः
मुकुटकडककटिसूत्राद्याभरणरूपेण खलु धारयन्ति यस्तु महाकदम्बः सुपार्श्वनिरूढो यास्तस्य कोटरेभ्यो विनिसृताः पञ्चायामपरिणाहाः पञ्चमधुधाराः सुपार्श्वशिखरात् पतन्त्यो अपरेणात्मानम् इलावृतमनुमोदयन्ति याह्युपयुञ्जानानां मुखनिर्वासितो वायुः समन्तात् शतयोजनम् अनुवासयति एवं कुमुदनिरूढो यः शतवरुषो नाम वटः तस्य स्कन्धेभ्यो नीचीनाः पयोदधिमधुघृतगुडान्नादि अम्बरशय्यासनाभरणादयः सर्व एव कामदुघानदाः कुमुदाग्रात् पतन्तः तमुत्तरे नेलावृतम् उपयोजयन्ति यानुपरुषाणानां न कदाचिदपि प्रजानां वलीपरितक्रमस्वेददौर्गन्ध्य जरामयमृत्युशीतोष्णवैवर्ण्योपसर्गादयः तापविशेषा भवन्ति यावज्जीवं सुखं निरतिशयमेव कुरङ्गकुररकुसुम्भवैकङ्कत्रिकूटशिशिरपतङ्गरुचकनिषधशिनीवास कपिलशङ्खवैदूर्यजारुधिहंसऋषभनागकालञ्जरनारद आदयो विंशतिगिरयो मेरोः कर्णिकाया इव केसरभूता मूलदेशे परित उपक्लुप्ताः जठरदेवकूटो मेरुं पूर्वेणाष्टादशयोजनसहस्रमुदगायतो द्विसहस्रं पृथुतुङ्गो भवतः एवमपरेण पवनपारियात्रो दक्षिणेन कैलासकरवीरो प्रागायतो एवमुत्तरतस्त्रिशृङ्गमकरावष्टभिरेतैः परिस्तृतोऽग्निरिव परितश्चकास्ति काञ्चनगिरिः मेरोर्मूर्धनि भगवत आत्मयोनेः मध्यत उपक्लुप्तां पुरीम् ऐतयोजनसाहस्रीं समचतुरस्रां शातकौम्भीं वदन्ति तामनुपरितो लोकपालानाम् अष्टानां यथादिशं यथारूपं तुरीयमानेन पुरोष्टौ उपक्लुप्ताः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे षोडशोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।